प्रतिष्ठामयो भुवस्तान ऊर्जे दधातना महेरणाय चक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामभो यस्य क्षयाय जिन्वथ आपो जनयथा च नः आपः पुनन्तु पृथिवीं पृथिवी पूता पुनातु माम् पुनन्तु ब्रह्मणस्पतिर्ब्रह्म पूता पुनातु माम् यदुच्छिष्टमभोज्यङ्गत्वा दुश्चरितं मम सर्वं पुनन्तु मामापो सतां च प्रतिग्रहग् स्वाहा अग्निष्टमामन्निष्टमन्युपतयश्चमन्युकृतेभ्यः पापेभ्यो रक्षन्ताम् यदह्ना पापमकार्षम् मनसा वाचा हस्ताभ्याम् पद्भ्यामुदरेण शिष्ण्या अहस्तदवलुम्पतो यत्किञ्च दुरितं मयि इदमहं माममृतयोनो सत्ये ज्योतिषि जुहोमि स्वाहा सूर्यश्च मामन्यश्च मन्युपतयश्च मन्युकृतेभ्यः पापेभ्यो रक्षन्ताम् यद्रात्रिया पापमकार्षम् मनसा वाचा हस्ताभ्याम् पद्भ्यामुदरेण शिष्ण्या रात्रिस्तदवलुम्पतो यत्किञ्च दुरितं मयि इदमहं माममृतयोनो सूर्ये ज्योतिषि जुहोमि स्वाहा ओमित्येकाक्षरं ब्रह्म अग्निर्देवता ब्रह्मजित्यार्षम् गायत्रं छन्दं परमात्मं स्वरूपम् सायुज्यं विनियोगम् आयातु वरदा देवी अक्षरं ब्रह्म संहितम् गायत्रीं छन्दसां मातेदं ब्रह्म जुषस्व मे यदह्नात् कुरुते पापं तदह्नात् प्रतिमुच्यते यद्रात्रियात् कुरुते पापं तद्रात्रियात् प्रतिमुच्यते सर्ववर्णे महादेवी सन्ध्या विद्ये सरस्वती ओजोऽसि सहोऽसि बलमसि भ्राजोऽसि देवानां धामनामासि विश्वमसि विश्वायुः सर्वमसि सर्वायुरभिभूरों गायत्रीमावाहयामि सावित्रीमावाहयामि सरस्वतीमावाहयामि छन्दर्षीणावाहयामि श्रियमावाहयामि गायत्र्या गायत्री छन्दो विश्वामित्रऋषिः सविता देवताग्निर्मुखं ब्रह्मा शिरो विष्णुर्हृदयगुं रुद्रः शिखा पृथिवी योनिः प्राणापानव्यानो दानसमाना सप्राणा श्वेतवर्णा साङ्ख्यायन सगोत्रा गायत्री चतुर्विंशत्यक्षरा त्रिपदा षट्कुक्षिः पञ्चशीर्षोपनयने विनियोग ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापो ज्योतिरसोमृतं ब्रह्म भूर्भुवः सुवरो उत्तमे शिखरे जाते भूम्यां पर्वतमूर्धनि ब्राह्मणेभ्योऽभ्यनुज्ञाता गच्छ देवि यथा सुखम् स्तुतो मया वरदा वेदमाता प्रचोदयन्ती पवने द्विजाता
वायुः पृथिव्यां द्रविणं ब्रह्मवर्चसं मह्यं दत्त्वा प्रजातुं ब्रह्मलोकम् कामोकारशीं नमो नमः कामोकारशीत् कामः करोति नाहं करोमि कामः कर्ता नाहं कर्ता कामः कारयिता नाहं कारयिता एष ते कामकामाय स्वाहा मन्युरकारशीं नमो नमः मन्युरकारशीन्मन्युः करोति नाहं करोमि मन्युः कर्ता नाहं कर्ता मन्युः कारयिता नाहं कारयिता एष ते मन्यो मन्यवे स्वाहा